रक्तप्रदरनिवारणस्तोत्रम् मङ्गलाचरणम्। ॐ नमो भगवत्यै आरोग्यप्रदायिन्यै। नमः शिवायै शक्त्यै च रोगदुःखनिवारिण्यै नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता, नमस्तस्यै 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 नमो नमः। ध्यानम्। रक्तवर्णान् रत्नमालां करुणामृतसागरां शूलचक्रधरां देवीं रोगसंहारकारिणीं शान्तां सौम्यां सुहस्यान्तां रक्तदोषविनाशिनीं ध्यायेत् सर्वार्थसिद्ध्यर्थं दिव्यतेजस्समन्विताम्। स्य श्रीरक्तप्रदरनिवारणशक्तिस्तोत्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः। आरोग्यप्रदा भगवती देवता ह्रीं बीजं क्लीं शक्तिः सौः कीलकम्। रक्तप्रदरनिवारणार्थे जपे विनियोगः। नमः शिरसि अनुष्टुप् छन्दसे नमः मुखे। आरोग्यप्रदाये देवताये नमः हृदि। ह्रीं बीजाय नमः गुहे। क्लीं शक्तये नमः पादयो। सौः कीलकाय नमः सर्वाङ्गे। अंगुष्ठाभ्यां नमः। ॐ प्लीं तर्जनीभ्यां नमः। ॐ सौःमध्यमाभ्यां नमः। ॐ ह्रीं अनामिकाभ्यां नमः। ॐ प्लीं कनिष्ठिकाभ्यां नमः। देवी रक्तप्रदरं हन्तु दुःखदारिद्र्यनाशिनी। आरोग्यं देहि मे नित्यं सौख्यसम्पत्प्रदायिनी। रक्तदोषं विनाशय त्वं जीवनं सुखमस्तु मे। त्वत्पादपद्मसेवायां मम भक्तिर्दृढा भवेत्। गुह्यं स्तोत्रमिदं पुण्यं रोगनाशकरं शुभं। भक्त्या यः पठते नित्यं तस्य सिद्धिर्न संशयः। कीलकं विमलं दिव्यं भक्तानुग्रहकारणं। मुक्तं भवति तत्क्षणात् सर्वरोगभयादपि।
पुञ्जिकारी क्लीं सौः परमं मन्त्रम् रोगनाशप्रदायकम् रक्तप्रदर दुःखघ्नं शक्तिबीजं नमोऽस्तु ते पुञ्जिकाया प्रभावेण शीघ्रं सिद्धिर्भवेत् ध्रुवम् अल्पजपेन देवेशि सम्पूर्णं फलमाप्नुयात् स्तोत्रम् नमस्ते जगदम्बिके रक्तदोषविनाशिनी तमेव शरणं देवि त्राहि मा दुःखसागरात् त्वं माता सर्वभूतानां जीवनस्य परायणं तत्त्वप्रसादान् महादेवी रोगमुक्तिर्भवेत् ध्रुवम् रक्तप्रदरपीडितानां तमेका शरणं परम् करुणार्द्रदृशा देवी पालयस्व नमोऽस्तु ते तमेव धनदा लक्ष्मी तमेव सुखदायिनी तमेव हि पराशक्ति रोगहन्त्री नमोऽस्तु ते भक्तानां वाञ्छितं सर्वं त्वत्पादाम्बुजसेवया लभ्यते नात्र संशयो सत्यं सत्यं वदाम्यहम् फलश्रुति इदं स्तोत्रं पठेद्यस्तु श्रद्धा भक्ति समन्वितः रक्तप्रदरनाशः स्यात् आरोग्यं लभते ध्रुवम् नारी वा पुरुषो वापि दुःखपीडा समन्वितः एकमासेन पठनेन सम्पूर्णं सुखमाप्नुयात् दुःखं ध्यायन्ते तीनननीयं यस्य तस्य चित् भक्ताय सिद्धचित्तालदीय सिद्धतरमीश्वरः इति श्रीरक्तप्रदर निवारण शक्ति स्तोत्रं सम्पूर्ण